श्रीमाता श्रीमहाराज्ञी श्रीमत्सिंहासनेश्वरी चिताग्निकुण्डसम्भूता देवकार्या समुद्यता उद्यद्भानुसहस्राभा चतुर्बाहुसमन्विता रागस्वरूपपास्याढ्या क्रोधाकारं कुशोज्ज्वला मनोरूपेक्षु कोदण्डा पञ्चतन्मात्रसायिका निजारुणा प्रभापूरा मज्जब्रह्माण्डमण्डला चम्पकाशोकपुन्नागा सौगन्धिकलसत्कच कुरुविन्धमनिश्रेणी कनत्कोटीरमण्डिता अष्टमी चन्द्रविभ्राजा दलिकस्थलशोभिता मुखचन्द्रकलाङ्काभा मृगनाभिविशेषका वदनस्मरमाङ्गल्या गृहतोरणचिल्लिका वक्रलक्ष्मी परिवाहा चलन्मीनाबलोचना नवचम्पकपुष्पाभा नासादण्डा विराजिता ताराकान्ति तिरस्कारी नासाभरणभासुरा कदम्बमञ्जरी क्लुप्ता कर्णपूरा मनोहरा ताटाङ्कयुगलीभूता तपनोडुपमण्डला पद्मरागा।